श्रीपरमात्मने नमः। ॐ यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिराशान्तनुं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् अस्तुवन्तः कं कर्मचन्तः प्राप्नुर्यामानवाः शुभम्। को धर्मा सर्वधर्माणां भवता परमो मतः किं जपनमुच्यते जन्तुर्जन्मसंसारबन्धनात्। ॐ भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम् अस्तुवन्नाम सहस्रेण पुरुषा सततोत्थितः तमेव चार्चयन्नित्यं भक्त्या पुरुषम् अव्ययम् ध्यायनम् अस्तुवन्मस्यश्चं यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षम् अस्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्राह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। ऐसे में सर्वधर्माणां धर्मो अधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् अस्तवैरर्चेन्नरः सदा। ॐ परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो अव्ययः पिता। यतः सर्वाणि भूतानि भ्रमन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभु भूतकृत भूतभृत भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षरयो च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपु श्रीमान् केशवा पुरुषोत्तमः सर्वः सर्वः शिवास्थाणुरभूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषिकेशः पद्मनाभो अमरः प्रभु विश्वकर्मा मनुस्त्वष्टा अस्थविष्टा अस्थवीरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रेककुब्धां पवित्रं मङ्गलं परम् ईशानः प्राणदा प्राणो ज्येष्ठा श्रेष्ठा प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञाकृतिरात्मवान् सुरेशा शरणं शर्म विश्वरेताः प्रजाभवः अहं संवत्सरो व्याला प्रत्यया सर्वदर्शनः अजा सर्वेश्वरः सिद्धिः सिद्धिः सर्वादिरिच्युतः वृषाकपिरमेयात्मा सर्वयोग विनिःसृतः
वसुर्वसुमना सत्या समात्मा संमिता समः अमोघा पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः अमृता शाश्वता स्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदिविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षासुराध्यक्षो धर्माध्यक्षा कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंष्टश्चतुर्भुजः ॐ भ्राञ्जिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामना प्रांशुर्मोघा शुचिरुर्जितः अतीन्द्रासङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपु श्रीमान् मेयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्यो सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यासत्यपराक्रमः निमिषो अनिमिषास्रग्भिः वाचस्पतिरुदादरधिः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षा सहस्रपात् आवर्तनो निवृतात्मा संवृता सम्प्रमर्दनः संवर्तको वानिरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग्विभुः सत्कर्ता सत्कृता साधुर्जहनुर्नारायणो नरः असंख्यो यो अप्रमेयात्मा विशिष्टा शिष्टकृङ्क्षुचिः सिद्धार्था सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्ता श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपः शिपिविष्टा प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रिद्धा स्पष्टाक्षरो मन्त्रश्चन्द्रांशुभास्करद्युतिः अमृतांशुद्भवो भानु शशबिन्दुः सुरेश्वरः औषधं जगता सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो अनलः कामः कामकृतकान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगा वर्तोनैकमायो महाशनः आदृश्योऽव्यक्तरूपश्च सहस्र अजितदनन्तजितः ॐ हरिः ॐ इष्टो अविशिष्टिताशिष्टेष्टासिखण्डिनहुषो वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहुरमहीधरः अच्युता प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानं प्रमत्ता प्रतिष्ठितः अस्कन्धा स्कन्धरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत् महार्धिर्ऋद्धो वृद्धात्मा
महाक्षो गरुडध्वजः अतुलासरभो भीमा समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासनः उद्भवाशोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धि परमस्पष्ट तुष्टपुष्टः सुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो अनयः वीराशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठा पुरुषः प्राणा प्राणदा प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्य वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः अस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विन्नास्तविष्टो अभूरधर्मयूपो महामखः नक्षत्रनिर्मिनक्षत्री क्षमा क्षमा समीहनः यज्ञैज्यो महेज्यश्च क्रतुसत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रता सुमुखा सूक्ष्मा सुघोषा सुखदा सुहृत् मनोहरो जितक्रोधो वीरबाहुरविदारणः स्वापना स्ववशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसच्छरमक्षरम् अभिज्ञाता सहस्रांशुरविधाता कृतलक्षणः गभस्ति नेमि सस्वस्था सिंहो भूत महेश्वरः आदिदेवो महादेवो देवेशो देव भृदगुरुः उत्तरो गोपितरगोप्ता ज्ञानगम्यः पुरातनः शरीरभूत भृदभोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो अमृतपः सोमः पुरोजित पुरुषोत्तमः विनयो जया सत्यसन्धो दाशारः सात्वतां पतिः ॐ हरिः ॐ जियो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भोनिधर अनन्तात्मा महोदधिशयो अन्तकः हरिः ॐ अजो महारः स्वभाव्यो जितामित्रा प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदिस्त्रिदशाध्यक्षो महाशृङ्गाकृतान्तकृत महावराहो गोविन्दः सुषेणा कनकान्दगी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधास्वाङ्गो अजिता कृष्णो दृढाशङ्करशरणो अच्युतः वरुणो वारुणो वृक्षा पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुध आदित्यो ज्योतिरादित्या सहिष्णुरगतिसत्तमः सुधन्वाखण्ड परशुर्दारुणो द्रविणप्रदः दिविस्पृक्सर्वदृग्व्यासो वाचरस्पतिरयोनिजः त्रिसामासामगासाम निर्वाणभेषजम्भिषक संन्यासकृक्षमा शान्तो निष्ठा शान्तिपरायणं शुभाङ्गा शान्तिदा स्रष्टा कुमुदा कुवलेशया गोहितो गोपितर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेपा क्षेमकृक्षिवः श्रीवक्षा श्रीवासा श्रीपतिं श्रीमतां वरः श्रीदा श्रीशा श्रीनिवासा श्रीनिधि श्रीविभावनः श्रीधरा श्रीकरा श्रेया श्रीमान् लोकत्रयाश्रयः स्वक्षा स्वङ्गा सदानन्दो नन्दिर्ज्योति गणेश्वरः विजितात्मा
विधेयात्मा सत्कीर्तिक्षिन् संशयः उदीर्णा सर्वतक्षुर्निशा शाश्वतस्थिरा भूषयो भूषणो भूतिर्विशोकाशोकनाशना अर्चिता कुंभो विशुद्धात्मा विशोधना अनिरुद्धो अप्रतिरथा प्रद्युम्नो अमित विक्रमः कालनेमि निहाम्बीरा शौरी सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवा केशिहा हरिः कामदेवा कामपालः कामी कांता कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरो अनंतो धनंजयः ब्रह्मण्यो ब्रह्मकृद ब्रह्मा ब्रह्म विवर्धनः ब्रह्मविद ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्म क्रतुर्महायज्वा महायज्ञो महाहवे। हरि ओम। अस्तभ्या अस्तवप्रिया अस्तोत्रम स्तुति स्तोतारणप्रिया पूर्णया पूरयिता पुण्या पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गति सत्कृते सत्ता सद्भूति सत्परायणा सूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः भूता वासो वासुदेवा सर्वासु निलयो अनलः दर्पः दर्पदो दृप्तो दुर्धरो अथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्ता शतमूर्तिशताननः एकोनैकः सवाकः किं यदत्तपदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चंदनांगदी वीरः विषमः शून्यो घृताशीरश्चलश्चलः। हरि ओम। अमानिमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजवृषो द्युतिधरा सर्वशस्त्रभृतां वरः प्रग्रहो निर्ग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुर्चतुश्चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेद विदेकपात समावर्तो अनिवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगा सुतन्तुस्तनतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवा सुंदरा सुंदो रत्ननाभा सुलोचना अर्को वाजसना श्रृंगी जयंता सर्वविजयी सुवर्णबिंदुरक्षोभ्या सर्ववागीश्वरेश्वरा महाहृदो महागर्तो महाभूतो महानिधि कुमुदा कुंदरा कुंदा परजन्या पावनो अनिला अमृताशो अमृतवपु सर्वज्ञा सर्वतोमुखा सुलभा सुव्रता सिद्धा शत्रुजिक्ष शत्रुतापनः न्यग्रोधो दुम्बरो अश्वस्थश्चाडूरान्ध्रनिषूदनः। हरि ओम। सहस्रार्ची सप्तजिह्वा सप्तैधा सप्तवाहन अमूर्तिरनघो अचिन्त्यो भयकृद भयनाशनः अनुर्बृहत कृशास्तूलो गुणभूभृर्निर्गुणो महान् अधृता स्वास्या प्रागवंशो वंशवर्धनः भारभृत कथितो योगी योगी सा सर्वकामदा आश्रमाश्रमणाक्षाम सुपर्णो वायुवाहन धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजिता सर्वसहो नियन्ता नियमो अयमः। हरि ओम। सत्ववाना सात्विका सत्या सत्यधर्म परायणा अभिप्राया प्रियारोहः प्रियकीर्तिर्प्रियवर्धिना व्यायस गति ज्योतिर्सुरुचिर्हुत भुग्विभु रविर्विरोचना सूर्या सविता रविलोचना अनंतो हुत भुग्भोक्ता सुखदो नैक जो अग्रजा अनिर्विन्ना सदा मर्षि लोकाधिष्ठानम् अद्भुतम् सनातनतमः कपिला कपिरप्ययः
स्वस्ति दाः स्वस्ति कृत स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। हरि ओम्। आरौद्राकुण्डली चक्रे विक्रम्य मूर्जितशासना सप्तातिगः शब्दसः शिशिरा सर्वरीकरः अक्रूरापेशलो दक्षो दक्षिणाशमित्लां वरः विद्वत्तमो वीतभया पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणात् सन्तो जीवनपर्यवस्थितः अनन्तरूपो अनन्तश्रीर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदा जननो जन्म जन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासा प्रजागरः ऊर्ध्वगासतपथाचारा प्राणदा प्रणवापणः प्रमाणं प्राणनिलयं प्राणभृत प्राणजीवनम् तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युर्जरातिगः। हरिः ओम्। ॐ भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञा यज्ञाङ्ग्यो यज्ञवाहनः यज्ञभूद्यज्ञकृद्यज्ञी यज्ञभुज्ञसाधनः यज्ञान्तकृद्यज्ञ गुह्यमन्नादयो च आत्मयोनि स्वयं जातो वैशाखः सामगायनः देवकीनन्दनः श्रेष्ठा क्षितिशः पापनाशनः शङ्खभृन्नन्दगी चक्रे सार्धधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः ॐ नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं या इदं शृणुया नित्यं यशापि परकीर्तयेत् नाशुभं प्राप्नुयात् किंचित् सोऽमुत्रेः च मानवः वेदान्तगो ब्राह्मणास्ता स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्ध्या स्यात् शूद्रः सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्राजार्थी प्राप्नुयात् प्रजाम् भक्तिमान्या सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यसा प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेया प्राप्नोत्यन्न उत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोदितेमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतान्पन्न आपदः दुर्गान्यतिरत्याशु पुरुषा पुरुषोत्तमम् अस्तु वन्नाम सहस्रेण नित्यं भक्ति समन्विता वासुदेवाश्रयो मर्त्यो वासुदेव परायणम् सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युर्जरा व्याधिर्भयं नैवोपजायते इमम् अस्तवं धियानः श्रद्धा भक्ति समन्वितः युज्येतात्मसुखक्षान्ति श्रीधिः श्रीस्मृति कीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभां मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौ सचन्द्रार्कनक्षत्राखं दिशो भूरमहोदधिः वासुदेवस्य वीरेण विहृतानि महात्मनः ससुरासुरगन्धर्वं स यक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञयो च
सर्वागमनानाम् आचारः प्रथमं परिकल्पते। आचार प्रभो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः। जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं। योगो ज्ञान तथा साङ्ख्यं विद्याशिल्पादिकर्म च। वेदाशास्त्राणि विज्ञानमेतत्सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः। त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभोग्व्ययः। इमम् अष्टमं भगवतो विष्णोर्व्यासेन कीर्तितं। पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च। विश्वेश्वरम् अमजं देवं जगतः प्रभवाप्ययम्। भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्। विश्वेश्वर अमरजं देवं जगता प्रभवाप्ययं। भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्। न ते यान्ति पराभवम्। हरि ओम। प्रेम से बोलिए विष्णु भगवान की जय। बहुत बहुत धन्यवाद बंधुओं। जय श्री हरि।